अष्टपञ्चाशत् सर्गः। लङ्कावृत्तान्तकथनम्। ततस्तस्य गिरे शृङ्गे महेन्द्रस्य महाबलाः हनुमत्प्रमुखाः प्रीतिं हरयो जग्मुरुत्तमाम्। तं ततः प्रीतिसंहृष्टः प्रीतिमन्तं महाकपिं जाम्बवान् कार्यवृत्तान्तमपृच्छदनिलात्मजम्। कथं दृष्टा त्वया देवी कथं वा तत्र वर्तते तस्यां वास कथं वृत्तः क्रूरकर्मा दशाननः तत्त्वतः सर्वमेतन्नः प्रब्रूहि त्वं महाकपे श्रुतार्ताश्चिन्तयिष्यामो भूयः कार्यविनिश्चयम्। यश्चार्थस्तत्र वक्तव्यो गतैरस्माभिरात्मवान् रक्षितव्यं च यत्तत्र तद्भवान् व्याकरोतु नः। स नियुक्तस्ततस्तेन सम्प्रहृष्टतनूरुहः प्रणम्य शिरसा देव्यै सीतायै प्रत्यभाषत। प्रत्यक्षमेव भवता महेन्द्राग्रात् क्षमाप्लुतः उदधेर्दक्षिणं पारं काङ्क्षमाणः समाहितः। गच्छतश्च हि मे घोरं विघ्नरूपमिव भवम् काञ्चनं शिखरं दिव्यं पश्यामि सुमनोहरम् स्थितं पन्थानमावृत्य मेने विघ्नं च तं नगम् उपसङ्गम्य तं दिव्यं काञ्चनं नगसत्तमं कृता मे मनसा बुद्धिर्भेतव्योऽयं मयेति च प्रहतं च मया तस्य लाङ्गूलेन महागिरेः शिखरं सूर्यसङ्काशं व्यशीर्यत सहस्रधाम् व्यवसायं च तं बुद्ध्वा स होवाच महागिरिः पुत्रेति मधुरां वाणीं मनः प्रह्लादयन्निव पितृव्यं चापि मां विद्धि सखायं मातरिश्वनः मैनाकमिति विख्यातमिव सन्तं महोदधौ पक्षवन्तः पुरा पुत्र बभूवुः पर्वतोत्तमः चन्दतः पृथिवीं चेरुर्बाधमाना समन्तता श्रुत्वा नगानां चरितं महेन्द्रः पाकशासनः चिच्छेद भगवान् पक्षान् वज्रेणैषां सहस्रशः अहं तु मोक्षितस्तस्मात् तव पित्रा महात्मना मारुतेन तदा वत्स प्रक्षिप्तोऽस्मि महार्णवे रामस्य च मया साह्ये वर्तितव्यमरिन्दम रामो धर्मभृतां श्रेष्ठो महेन्द्र समविक्रमः एतत् श्रुत्वा वचस्तस्य मैनाकस्य महात्मनः कार्यमावेद्य तु गिरेरुद्यतं च मनो मम तेन चाहमनुज्ञातो मैनाकेन महात्मना स चाप्यन्तर्हितः शैलो मानुषेण वपुष्मता शरीरेण महाशैलः शैलेन च महोदधौ उत्तमं जवमास्ताय शेषं पन्थानमासितः ततोऽहं सुचिरं कालं वेगेनाभ्यगमं पथि तदा पश्याम्यहं देवीं सुरसां नागमातरं समुद्रमध्ये सा देवी वचनं मामभाषत मम पक्षप्रदिष्टस्त्वम् अमरैरहरिसत्तमः अतस्त्वां भक्षयिष्यामि विहितस्त्वं चिरस्य मे एवमुक्तः सुरसया प्राञ्जलि प्रणतः स्थितः विषण्णवदनो भूत्वा वाक्यं चेदमुदीरयन् रामो दशरथी श्रीमान् प्रविष्टो दण्डकावनं लक्ष्मणेन सह भ्रात्रा सीतया च परन्तपः तस्य सीता कृता भार्या रावणेन दुरात्मना तस्य सकाशं दूतोऽहं गमिष्ये रामशासनात् कर्तुमर्हसि रामस्य साहाय्यं विषये सति अथवा मैथिलीं दृष्ट्वा रामं चाकृष्टकारिणम् आगमिष्यामि ते वक्त्रं सत्यं प्रति शृणोमि ते एवमुक्ता मया सा तु सुरसा कामरूपिणी अब्रवीन्नातिवर्तेत कश्चिदेषवरो मम एवमुक्तः सुरसया दशयोचनमायतः ततोऽर्धगुणविस्तारो बभूवाहं क्षणेन तु मत्प्रमाणादिकं चैव व्यादितं तु मुखं तया तद्दृष्ट्वा व्यादितं चास्यं ह्रस्वं सकरवं वपुः तस्मिन् मुहूर्ते च पुनः बभूवाङ्गुष्ठमात्रकः अभिपत्याशु तद्वक्त्रं निर्गतोऽहं तत्क्षणात् अब्रवीत् सुरसा देवी स्वेन रूपेण मां पुनः अर्थसिद्ध्यै हरिश्रेष्ठ गच्छ सौम्य यदा सुखं
समानय च वैदेहीं राघवेण महात्मना सुखी भव महाबाहो प्रीतास्मि तव वानर ततोऽहं साधु साध्वीति सर्वभूते प्रशंसितः ततो अन्तरिक्षं विपुलं प्लुतोऽहं गरुडो यथा छाया निगृहीता च न च पश्यामि किञ्चन सोऽहं विगतवेगस्तु दिशो दश विलोकयन्न किञ्चित् तत्र पश्यामि येन मे अपहृता गतिः ततो मे बुद्धिरुत्पन्ना किं नाम गमने मम ईदृशो विघ्न उत्पन्नो रूपं यत्र न दृश्यते अधो भागेन मे दृष्टिः शोचता पातिता मया ततो अद्राक्षमहं भीमां राक्षसीं सलिलेशयाम् प्रहस्य च महानादमुक्तोऽहं भीमया तया अवस्थितमसम्भ्रान्तमिदं वाक्यमशोभनम् क्वासि गन्ता महाकाय क्षुदिताय ममेक्षितः भक्षः प्रीणय मे देहं चिरमाहारवर्जितम् बाणमित्येव तां वाणीं प्रत्यगृह्णामहं ततः हास्य प्रमाणादधिकं तस्याः कायम् अपूरयम् तस्याश्चास्यं महद्भीमं वर्धते मम भक्षणे न च मां साधु बुबुधे मम वा निष्कृतं कृतम् ततोऽहं विपुलं रूपं संक्षिप्य निमिषान्तरात् तस्या हृदयमादाय प्रपतामि नभस्थलं सा विसृष्टभुजा भीमापपातलवनाम्बसी मया पर्वतसङ्काशा निकृत्त हृदया सती शृणोमि खगतानां च सिद्धानां चारणैः सह राक्षसी सिंहिका भीमा क्षिप्रम् हनुमता हता तामत्वा पुनरेवाहं कृत्यमात्ययिकं स्मरन् गत्वा चाहं महाध्वानं पश्यामि नगरमण्डितं दक्षिणं तीरमुदधेर्लङ्का यत्र च सा पुरी अस्तं दिनकरे याते राक्षसां निलयं पुरम् प्रविष्टोऽहमविज्ञातो रक्षोभिर्भीमविक्रमैः तत्र प्रविशतश्चापि कल्पान्तगणसन्निभा अट्टहासं विमुञ्चन्ति नारिकाप्युत्थिता पुरः जिगांसन्तीं तदस्तां तु ज्वलदग्निशिरोरुहां सव्यमुष्टिप्रहारेण पराजित्य सुभैरवां प्रदोषकाले प्रविशं भीतयाहं तयोदितः अहं लङ्कापुरी वीरनिर्जिता विक्रमेण ते यस्मात् तस्माद्विजेतासि सर्वरक्षांस्य शेषतः तत्राहं सर्वरात्रं तु विचिन्वन् जनकात्मजां रावणान्तःपुरगतो चापश्यं हि सुमध्यमां ततः सीतामपश्यं स्तु रावणस्य निवेशने शोकसागरमासाद्य न पादमुपलक्ष्ये रोचता च मया दृष्टं प्राकारेण समावृतं काञ्चनेन विचित्रेण गृहोपवनमुत्तमं स प्राकारम् अवप्लुत्य पश्यामि बहुपादपम् अशोकवनिका मध्ये शिंशुपापादपो महान् समारुह्य च पश्यामि काञ्चनं कदलीवनम् अदूरे शिंशुपावृक्षात् पश्यामि वरवर्णिनीम् श्यामां कमलपत्राक्षिमुपवासं कृशाननां तदेकवाससंवीतां रजोद्वस्तशिरोरुहां शोकसन्तापदीनाङ्गीं सीतां भर्तृहिते स्थितां राक्षसीभिर्विरूपाभिः क्रूराभिरभिसंवृतां मां तशोणितभक्षाभिर्व्याघ्रीभिर्हरिणीमिव सा मया राक्षसी मध्ये तर्जमाना मुहुर्मुहुः एकवेणीधरा दीना भर्तृचिन्तापरायणां भूमिशय्या विवर्णाङ्गी पद्मिनीव हिमागमे रावणाद्विनिवृत्तार्था मर्तव्यकृतनिश्चया कथञ्चिन्मृगशाभाक्षी तूर्णमासादिता मया तां दृष्ट्वा तादृशीं नारीं रामपत्नीं यशस्विनीं तत्रैव शिंशुपावृक्षे पश्यन्नहमवस्थितः ततो हलहला शब्दं काञ्चीनूपुरमिश्रितं शृणोम्यादिकगम्भीरं रावणस्य निवेशने
ततोऽहं परमोद्विग्नः स्वरूपं प्रतिसंहरन् अहं तु शिंशुपावृक्षे पक्षीव गहने स्थितः ततो रावणदाराश्च रावणश्च महाबलः तं देशं समनुप्राप्ता यत्र सीता भवत्सिता तं दृष्ट्वा तवरारोहा सीता रक्षो गणेश्वरम् संकुञ्च्योरुस्तनौ पीनौ बाहुभ्यां परिरभ्य च वित्रस्तां परमोद्विग्नां वीक्षमाणां ततस्ततः प्राणं किञ्चिदपश्यन्तीं वेपमानां तपस्विनीं तामुवाच दशग्रीवः सीतां परमदुःखितां वाक्षिराः प्रपतितो बहुमन्यस्व भामिनी यदि चेत् त्वं तु दर्पान् मां नाभिनन्दसि गर्विते द्वौ मासावन्तरं सीते वास्यामि रुधिरं तव एतत् श्रुत्वा वचस्तस्य रावणस्य दुरात्मनः उवाच परमक्रुद्धो सीतावचनमुत्तमम् राक्षसाधमरामस्य भार्याममिततेजसः इक्ष्वाकुकुलनाथस्य स्नुषां दशरथस्य च अवाच्यं वदतो जिह्वा कथं न पतिता तव किञ्चिद्वीर्यं तवानार्य यो मां वर्तुरसन्निधौ अपहृत्यागतः पापतेन दृष्टो महात्मना न त्वं रामस्य सदृशो दास्यप्यस्य न युज्यसे अजेय सत्यवादी च प्रणश्लाघी च राघवः जानक्या परुषं वाक्यम् एवमुक्तो दशाननः यज्वालसहसा कोपाच्चित्तास्थ इव पावकः विवृत्य नयने क्रूरे मुष्टिमुद्यम्य दक्षिणं मैथिलीं हन्तुमारब्धा स्त्रीभिर्हाहाकृतं तदा स्त्रीणामध्यात् समुत्पत्य तस्य भार्या दुरात्मनः वरामण्डोदरी नाम तया च प्रतिषेधितः उक्तश्च मधुरां वाणीं तया स मदनार्दितः सीतया तव किं कार्यं महेन्द्र समविक्रम देवगन्धर्वकन्याभिः यक्षकन्याभिरेव च सादं प्रभो रमस्वेह सीतया किं करिष्यसि ततस्ताभिः समेताभिर्नारीभिः स महाबलः प्रसाद्य सहसा नीतो भवनं स्वं निशाचरः याते तस्मिन् दशग्रीवे राक्षस्यो विकृताननाः सीतां निर्भत्स्ययामासु वाक्यैः क्रूरैः सुदारुणैः तृणवद्भाषितं तासां गणयामास जानकी गर्जितं च तदा तासां सीतां प्राप्य निरर्थकम् तदा गर्जितनिश्चेष्टा राक्षस्य पिशिताशनाः रावणस्य शशं सुस्ताः सीता व्यवसितं महत् ततस्ता सहिता सर्वा भीताशा निरोद्यमाः परिक्षिप्य समन्तात् तां निद्रावश्यमुपागताः तासु चैव प्रसुप्तासु सीता भर्तुहिते रता विलप्य करुणं दीना प्रशुशोच सुदुःखिता तासां मध्यात् समुत्थाय त्रिजटावाक्यमब्रवीत् आत्मानं खादत क्षिप्रं न सीता विनशिष्यति जनकस्यात्मजा साध्वी स्नुषा दशरथस्य च स्वप्नो ह्यद्य मया दृष्टो दारुणो रोमहर्षणः रक्षसां च विनाशाय भर्तुरस्य जयाय च अलमस्मात् परित्रातुं राघवाद्राक्षसीगणम् अभियाचाम वैदेहीमेतद्धि मम रोचते यस्याह्येवं विधः स्वप्नो दुःखिताया प्रदृश्यते सा दुःखैर्विविधैर्मुक्ता सुखामाप्नोत्यनुत्तमम् प्रणिपाता प्रसन्ना हि मैथिली जनकात्मजा ततः सा ह्रीमती बाला भर्तुर्विजय हर्षिता अवोचद्यदि तत्तथ्यं भवेयं शरणं हि वः तां चाहं तादृशीं दृष्ट्वा सीताया दारुणां दशां चिन्तयामास विक्रान्तो न च मे निवृतं मनः सम्भाषणार्थं च मया जानक्याश्चिन्तितो विधिः इक्ष्वाकूणां हि वंशस्तु ततो मम पुरस्कृतः श्रुत्वा तु गदितां वाचं राजश्रीगणपूजितां प्रत्यभाषत मां देवी बाष्पैः पिहितलोचना कस्त्वं केन कथं चेह प्राप्तो वा नरपुङ्गव
का च रामेण ते प्रीतिस्तन्मे शंसितुमर्हसि तस्यास्तद्वदनं तस्यास्तद्वचनं श्रुत्वा ह्यहमप्यब्रवं वचः देवी रामस्य भर्तुस्ते सहायो भीमविक्रमः सुग्रीवो नाम विक्रान्तो वानरेन्द्रो महाबलः तस्य मां विद्धि भृत्यं त्वं हनुमन्तमिहागतं भर्त्राहं प्रेषितस्तुभ्यं रामेणाक्लिष्टकर्मणा इदं च पुरुषव्याघ्रः श्रीमान् दाशरथि स्वयम् अङ्गुलीयमभिज्ञानमदातुभ्यं यशस्विनी तदिच्छामि त्वया ज्ञप्तं देवी किं करवाण्यहं रामलक्ष्मणयोः पार्श्वं नयामि त्वां किमुत्तरम् एतत् श्रुत्वा विदित्वा च सीता जनकनन्दिनी आह रावणमुत्साद्य राघवो मां नयत्विति प्रणम्य शिरसा देवी महामार्यामनिन्दितां राघवस्य मनोह्लादमभिज्ञानमया शिशम् अथ मामब्रवीत् सीता गृह्यताम् अयमुत्तमः मणिर्येण महाबाहो रामस्त्वां बहुमन्यते इत्युक्त्वा तु वरारोह मणिः प्रवरमद्भुतं प्रायच्छत् परमोद्विग्ना वाचा मां सन्धिदेशः ततस्तस्यै प्रणम्याहं राजपुत्रैः समाहितः प्रदक्षिणं परिक्रामन् निहाभ्युद्गतमानसः उत्तरं पुनरेवेदं निश्चित्य मनसा तया हनुमन्मम वृत्तान्तं वक्तुमर्हसि राघवे यदा श्रुत्वैव न चिरात् तावुभौ रामलक्ष्मणौ सुग्रीवसहितो वीरावुपेयातां तथा कुरु यद्यन्यदा भवेदेतद्द्वौ मासौ जीवितं मम न मां रक्षति काकुत्स्थो म्रिये साह मनाथवत् तच्छ्रुत्वा करुणं वाक्यं क्रोधो मामभ्यवर्धत उत्तरं च मया दृष्टं कार्यशेषमनन्तरं ततो अवर्धत मे काय सदा पर्वतसन्निभः युद्धकाङ्क्षी वनं तच्च विनाशयितुमारभे तद्भग्नं वनषण्डं तु भ्रान्तत्रस्तमृगद्विजम् प्रतिबुद्धा निरीक्षन्ते राक्षस्यो विकृताननाः मां च दृष्ट्वा वने तस्मिन् समागम्य ततस्ततः ताः समभ्यागताः क्षिप्रं रावणाय च चक्षिरे राजन्वनमिदं दुर्गं तव भग्नं दुरात्मना वानरेण ह्यविज्ञाय तव वीर्यं महाबलं दुर्बुद्धेस्तस्य राजेन्द्र तव विप्रियकारिणः वधमाज्ञापय क्षिप्रं यथासौ विलयं व्रजेत् तच्छ्रुत्वा राक्षसेन्द्रेण विसृष्टः वृषदुर्जयाः राक्षसा किङ्करा नाम रावणस्य मनोनुगाः तेषामशीतिसाहस्रं शूलमुद्गरपाणिनां मया तस्मिन् मनोद्देशे परिघेन निषूदितं तेषां तु हतशेया एते गत्वा लघुविक्रमाः निहतं च महत् सैन्यं रावणाय च चक्षिरे ततो मे बुद्धिरुत्पन्ना चैत्यप्रासादमाक्रमम् तत्र स्थान् राक्षसान् हत्वा शतं स्तम्भेन वै पुनः ललामभूतो लङ्काय स च विध्वंसितो मया तथा प्रहस्तस्य सुतं जम्बुमालिनमादिशत् राक्षसैर्बहुभिः सार्धं घोररूपैर्भयानकैः तमहं बलसम्पन्नं राक्षसं रणकोविदं वर्येणातिघोरेण सूरयामि सहानुगम् तच्छ्रुत्वा राक्षसेन्द्रस्तु मन्त्रीपुत्रान् महाबलान् स्वदातिबलसम्पन्नान् प्रेषयामास रावणः वर्गेणैव तान् सर्वान् नयामि यमसादनम् मन्त्रीपुत्रान् हतान् श्रुत्वा समरे लघुविक्रमान् पञ्चसेनाग्रगान् शूरान् प्रेषयामास रावणः तानहं सह सैन्यान् वै सर्वानेवाभ्यसूदयम् ततः पुनर्दशग्रीवः पुत्रमक्षं महाबलं बहुभिः राक्षसैः सार्धं प्रेषयामास रावणः तं तु मन्दोदरीपुत्रं
कुमारं रणपण्डितं सहशाखं समुत्क्रान्तं पादयोश्च गृहीतवान् चर्मासीनं शतगुणं भ्रामयित्वा व्यपेशयं समक्षमागतं भग्नं निशम्य सदशाननः तत इन्द्रजितं नाम द्वितीयं रावणसुतं व्याधिदेशसुसंक्रुद्धो बलिनं युद्ध दुर्मदम् तच्चाप्यहं बलं सर्वं तं च राक्षसपुङ्गवं नष्टौजसं रणे कृत्वा परं हर्षमुपागमम् महता हि महाबाहुः प्रत्ययेन महाबलः प्रेषितो रावणेनैव सह वीरैर्मदोत्कटैः तो विषह्यं मां बुद्ध्वा स्वसैन्यं चावमर्दितं रामेणास्त्रेण स तु मां प्रबध्नाच्चातिवेगितः रज्जुभिश्च बन्धुस्ते ततो मां तत्र राक्षसाः रावणस्य समीपं च गृहीत्वा मामुपानयन् दृष्ट्वा सम्भाषितश्चाहं रावणेन दुरात्मना पृष्टश्च लङ्कागमनं राक्षसानां च तं वदं तत्सर्वं च मया तत्र सीतार्थमिति जल्पितम् अस्यास्तु दर्शनाकाङ्क्षी प्राप्तस्त्वद्भवनं विभो मारुतस्यौरसः पुत्रो वानरो हनुमानहं रामदूतं च मां विद्धि सुग्रीव सचिवं कपिं सोऽहं दूत्येन रामस्य त्वत्सकाशमिहागतः सुग्रीवश्च महातेजाः स त्वां कुशलमब्रवीत् धर्मार्थकामसहितं हितं पथ्यमुवाच च वसतो दृश्यमूके मे पर्वते विपुलद्रुमे राघवो रणविक्रान्तो मित्रत्वं समुपागतः तेन मे कथितं राज्ञा भार्या मे रक्षसा हृता तत्र साहाय्यमस्माकं कार्यं सर्वात्मना त्वया मया च कथितं तस्मै बालिनश्च वदं प्रति तत्र साहाय्यहेतोर्मे समयं कर्तुमर्हसि वालिना कृतराज्येन सुग्रीवेण सह प्रभुः चक्रेऽग्नि साक्षिकं सख्यं राघवः सह लक्ष्मणः तेन वालिनमुत्पाद्य शरेणेकेन संयुगे वानराणां महाराजः कृतः स प्लवतां प्रभुः तस्य साहाय्यमस्माभिः कार्यं सर्वात्मना त्विह तेन प्रस्तापितस्तुभ्यं समीपमिह धर्मतः क्षिप्रमाणीयतां सीता दीयतां राघवाय च यावन्न हरयो वीरा विदमन्ति बलं तव वानराणां प्रभावो हि नागेन विदितः पुरा देवतानां सकाशं च ये गच्छन्ति निमन्त्रिताः इति वानरराजस्त्वाम् आहेत्य अभिहितो मया मामैक्षत ततः क्रुद्धश्चक्षुषा प्रदहन्निव तेन बध्योऽहमाज्ञप्तो रक्षसा रौद्रकर्मणा मत्प्रभावमविज्ञाय रावणेन दुरात्मना ततो विभीषणो नाम तस्य भ्राता महामतिः तेन राक्षसराजोऽसौ याचितो मम कारणात् नैवं राक्षसशार्दूल त्यज्यतामेष निश्चयः राजशास्त्रव्यपेतो हि मार्गः संसेव्यते त्वया भूतवध्या न दृष्टा हि राजशास्त्रेषु राक्षसदूतेन वेदितव्यं च यदार्थं हितवादिना सुमहत्यपराधेऽपि दूतस्य स्थूलविक्रमविरूपकरणं दृष्टं न वधोऽस्ति शास्त्रतः विभीषणेनैव मुक्तो रावणः सन्धिदेशतान् राक्षसानेतदेवास्य लाङ्गूलं दह्यतामिति ततस्तस्य वचः श्रुत्वा मम पुच्छं समन्ततः वेष्टितं शणवल्कैश्च जीर्णैः कार्पासजैः पटैः राक्षसाः सिद्धसन्नाः ततस्ते चण्डविक्रमाः तदा दहन्त मे पुच्छं निघ्नन्तः काष्ठमुष्टिभिः बद्धस्य बहुभिः पाशैर्यन्त्रितस्य च राक्षसैः न मे पीडा भवेत् काचिदृक्षोर्नगरीं दिवा ततस्ते राक्षसाः शूरा बद्धं मामग्निसंवृतम् अघोषयन् राजमार्गे नगरद्वारमागताः ततोऽहं सुमद्रोपं संक्षेप्य पुनरात्मनः विमोचयित्वा तं बन्धं प्रकृतिस्तस्थितः पुनः
आयसं परिघं गृह्य तानि रक्ष्यांस्य सूदयं ततस्तन्नगरद्वारं वेगेनाप्लुतवानहम् पुच्छेन च प्रदीप्तेन तां पुरीं साट गोपुराम् असम्भ्रान्तोऽहं मदहं युगान्ताग्नेरिव प्रजाः नष्टा जानकी व्यक्तं न ह्यदग्धः प्रदृश्यते लङ्कायां कश्चिदुद्देशः सर्वा भस्मीकृता पुरी दहता च मया लङ्कां दग्धा सीता न संशयः रामस्य हि महत्कार्यमेदं विदधीकृतम् इति शोकसमाविष्टचिन्तामहमुपागतः अथाहं वाचमश्रौषं चारणानां शुभाक्षराम् जानकी न च दग्धेति विस्मयोदन्त भाषिणां ततो मे बुद्धिरुत्पन्ना श्रुत्वा तामद्भुतां गिरम् अदग्धा जानकीत्येव निमित्तैश्चोपलक्षिता दीप्यमाने शूलाङ्गूले न मां दहति पावकः हृदयं च प्रहृष्टं मे वातासुरभिगन्धिनः तैर्निर्मितैश्च दृष्टा तैः कारणैश्च महागुणैः ऋषिवाक्यैश्च सिद्धार्थैरभवं दृष्टमानसः पुनः दृष्ट्वा च वैदेहीं विसृष्टश्च तया पुनः ततः पर्वतमासाद्य तत्र अरिष्टमहं पुनः प्रतिप्लवनमारेदे युष्मद्दर्शनकाङ्क्षया ततः पवनचन्द्रार्क सिद्धगन्धर्वसेवितं पन्तानमहमाक्रम्य भवतो दृष्टवानिह राघवस्य प्रभावेन भवतां चैव तेजसा सुग्रीवस्य च कार्यार्थं मया सर्वमनुष्ठितम् एतत् सर्वं मया तत्र यथावदुपपादितम् अतो यत्कर्मशेषं तत् सर्वं क्रियतामिति इति श्रीमद् रामायणे सुन्दरकाण्डे 8पंचाशः सर्गः।